ओम हरि ओम सहस्रशी रिखा पुरुष सहस्राक्ष सहस्रपात स भूमिको सर्वतस्तृत्वा तेतिषट पुरुष एवेदको सर्वं जद्भूतं जच्छभाव्यं मा उतामृत तस्येषानो जदन्येनातिरोहति एतावानस्य महिमा तु ज्ञायोश्च पुरुषः पादोषेह पादोशे विश्वाभूतानि त्रिपादशे मृतन्तिभि त्रिपादोर्ध्वदैपुरुषः पादोशे हा भवत् पुनः ततो विखं विक्रमशासनानशने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अतिरिष्ठ पश्चात् भूमिमथो पुरः तस्माद् ज्ञात सर्वभूतः संवृतं बृहदाज्यं पशुस्ताचक्रे वायव्यानारण्यग्रम्यश्चे तस्माद् ज्ञात सर्वभूतः संवृतं बृहदाज्यं पशुस्ताचक्रे वायव्यानारण्यग्रम्यश्चे तस्माद् चन्द्रमा मनसो जातशिशोः सूर्यो अजायत श्रोत्राद्वायश्च प्राणस्य मुखादग्निरजायत ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदशजद्वैश्यः पृथिव्यङ्गशूद्रो अजायत श्री सदै लक्ष्मीश्च पत्न्या बहुरात्रे पार्श्वे नक्षत्राणि रूपमसिनो व्याप्तं मैष्णान्निखाणं मम मयिघाण सर्वलोकं मयिघाण हरि ओं स्वस्ति नैन्द्रवाः स्वस्ति नः पूखा विश्ववेदाः स्वस्ति नस्त्राक्षि अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु भद्रं गर्णेभिः शृणुयामदेवा भद्रं पशेमाक्षभिस्तत्राः स्थिरैरङ्गैः दृष्ट्वा कुशस्तनुर् पृभ्यसेमहि देवहितं जदायुः द्यौः शान्तिरन्तरिक्षकौ शान्तिः पृथिवी शान्तिरापः शान्तिरौखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः
शांति ब्रह्म शांति हे सर्वगुण शांति हे शांतिरेव शांति हे सामा शांतिरेधि।